శ్రీ విష్ణు షోడశనామ స్తోత్రం. औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनं जलमध्ये वराहं च पार्वती रघुनन्दनं गामने वामनं चैव सर्वलोकेषु माधवं षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते. षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते. सर्वपापविनिर्मुक्तो विष्णुलोके महीयते. सर्वपापविनिर्मुक्तो विष्णुलोके महीयते. Thank you for watching this video. Please do like, share and subscribe.